चरणं शरणं गच्छामि। अप्रैल् मासाय मासिकपत्रम्। इदं P3Y मासिकपत्रस्य संस्कृतभाषायाम् अनुवादः अस्ति। P3Y शिक्षिका वा प्रेरका श्रीमती भारतीया महोदया तत्त्वावधाने कुर्वन् इदं मासिकपत्रम् 1 अप्रैल 2024 तारिकात् 1 मई 2024 तारिकापर्यन्तम् इदं सम्पूर्णमासं भवतः सर्वान् जनान् परमजयः शक्त्या महन्तः लाभाः लभ्यन्ताम्। पत्रस्य पूर्वाणि 8 वाक्यानि सन्ति। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करता हूँ, करती हूँ। परम जी, इदम् अप्रैल मासस्य मासिकपत्रे स्वशक्तिं यच्छ। अधुना इदं पत्रं कृत्वा इदं सम्पूर्णमासं महती सुखकारी भवतु। अस्मिन् मासे भूयमाना सर्वा P3Y कक्षा अवश्यम् उपस्थिष्यामि। अस्मिन् मासे आगामि चैत्रनवरात्रान् अधिकतमं सुखकारी कर्तुं 9 अप्रैल 2024 तारिकात् 17 अप्रैल 2024 तारिकापर्यन्तं सर्वाः P3Y नवरात्रिविशेषकक्षाः परमधामे आगत्य अथवा ऑनलाइन माध्यमेन अवश्यम् उपस्थिष्यामि। अस्मिन् नवरात्रि उत्सवे परमजयः शक्त्या माँ दुर्गाम् अधिकतमं प्रसिद्धं कर्तुं स्व तथा स्वपरिवारस्य सदस्याभिः इच्छापूर्तिशक्तिं लभ्यार्थं यथासम्भव स्वगृहे, आवासे, आपणे, कार्यालये परमोत्सवं P3Y कक्षानाम् ऑफलाइन वा ऑनलाइन आयोजनं करिष्यामि। प्रचारस्य अधिकतमं शक्तिं लभ्यार्थं कस्मिंश्चित् मित्रस्य गृहे वा परिचितस्य गृहे P3Y नवरात्रिकक्षायाः आयोजनं करिष्यामि। परम जी, अहं स्वबृहद् इच्छापूर्तिशक्तिं लभ्यार्थं 7 अप्रैल 2024 तारिके बुधवासरे भूयमाना P3Y रामनवमी महोत्सवम् ऑफलाइन वा ऑनलाइन अवश्यम् उपस्थिष्यामि। सेक्टर 19 फरीदाबाद नगरे स्थितं महाराज अग्रसेन भवनम् आगत्य महोत्सव कक्षाम् उपस्थितं भूत्वा भूरि सुखं प्राप्नवानि। परम जी, इदं मम अनुभवम् अस्ति यत् महोदये परम जी, इदं मम अनुभवम् अस्ति यत् महोत्सवे वदत् इच्छा शीघ्रं पूर्णं भवति। अतः इदं P3Y रामनवमी महोत्सवे अपि इच्छापत्रं विनिर्मित्य परमजियै अर्पणं कृत्वा स्वबृहद् इच्छापूर्तिशक्तिं लब्धिष्यामि। इदं रामनवमी महोत्सवात् आगामी P3Y महोत्सवपर्यन्तं स्वास्थ्यनिरोगिताशक्तिं लभ्यार्थं सपरिवार महोत्सवे आगत्य परमजलं परमभोजं च ग्रहीष्यामि। P3Y सिद्धसाहित्यं महोत्सवे क्रीत्वा प्रयोगं च कृत्वा जीवनम् अधिकतमं सुखकारी करवाणि। अधिकतमं पुरा वा नवीनजनानां P3Y रामनवमी महोत्सव सम्बन्धी सूचनां दत्त्वा प्रचारशक्तिं लभै इति मनोबलं मम प्रयच्छ। परम जी, इदम् आगामी मासं मम व्यापार वा जीविका हेतु अतीव सुखकारी भवतु। अतीव आय एधताम्, अभिवृद्धि एधताम्। यथोचित प्रकारेण धनार्जनं करवाणि, उचित प्रकारेण व्ययं करवाणि। किञ्चित् धनं सञ्चयं कृत्वा अर्जित धनस्य किञ्चित् मात्र धनं P3Y प्रचारे प्रसारे अपि व्ययं कर्तुं शक्नोमि। परिश्रमेण अर्जितं धनम् अपव्यये, औषधिशुल्के, चिकित्सकस्य शुल्के अपव्ययं न भवन्तु। मांसस्य वर्धने, पशुपालने च P3Y कृत्वा भूरि लाभाः भवन्तु। केनापि कारणेन भवितः ऋणात् शीघ्रं मुक्तं भवानि। निमज्जितं धनं शीघ्रं प्रत्यावर्तत। विपण्याः मन्द्याः प्रतियोगितायाः ऋतोः केनापि दुष्प्रभावं मम व्यापारे वा जीविकोपार्जने न भवन्तु। एतदर्थं प्रतिवासरे प्रतिरविवासरे प्रातः 11 वादने भूयमाना सजीव ऑनलाइन वा ऑफलाइन लक्ष्मी समृद्धि कक्षे अवश्यम् उपस्थिष्यामि। अपि च गूगल मीटे भूयमाना P3Y लक्ष्मी समृद्धि अनुसंधान कक्षाम् उपस्थितं भूत्वा
अहम् अतीव सुखिनः धनिनः भवामि इति शक्तिं प्रयच्छ। ऋतुपरिवर्तनस्य दुष्प्रभावेण सर्दी, कासः, कफः आदि संक्रामक विषाणुभिः ऋतोः सम्बन्धी अन्यरोगेण आपदाविपदया च सुरक्षार्थं रोगप्रतिरोधक्षमताम् एधार्थं परं विभूतिं धारयित्वा परं प्रतीकं परं शक्तिजलं स्नानजलेन सह मिश्रितं कृत्वा स्नानविधिं कृत्वा परं तैलं प्रयोगं करिष्यामि। अन्य केनापि प्रकारस्य रोगेण सुरक्षार्थं 28 अप्रैल 2024 अन्त्ये रविवासरे सायं 7 P3Y मासिक रोग निवारण कक्षां तथा गूगल मीटे भूयमाना P3Y रोग निवारण अनुसंधान कक्षाम् अवश्यम् उपस्थिष्यामि। परमजी, पितॄणाम् आशीर्वादम् अनुकूलता च परिवारे भवन्तु। बाधायुक्तकार्याणि शीघ्रं पूर्णं भवन्तु। पितरः तृप्तं भूत्वा वंशजनानाम् आशीर्वादं यच्छत्। अपि च केनापि प्रकारस्य भाग्यदोषात्, कुदृष्टिप्रभावात्, मायावीशक्तिप्रभावात्, विरोधिनां कुप्रभावात्, ग्रहदोषात्, वास्तुदोषात्, कालसर्पदोषात् निवारणार्थं P3Y सजीव अमावस्या कक्षाम् 8 अप्रैल 2024 अवश्यम् उपस्थिष्यामि। अधिकतमं लाभार्थं यथासम्भव स्वगृहे P3Y अमावस्या गूगल मीट कक्षाम् आयोजनं करिष्यामि। परमजी, प्रचारस्य अधिकतमं शक्तिं प्राप्त्यर्थम् एतानि कक्षाणि स्वयम् उपस्थितं भवामि। अन्येषाम् अपि सूचनां दास्यामि, येन अन्यान् जनान् अपि P3Y कृत्वा सुखी जीवनस्य माध्यमं प्राप्नुवन्तु। परमजी, मह्यं शब्दानि यच्छ, वाणीं यच्छ, मनोबलं यच्छ, येन अहम् अज्ञातेषु जनेषु अपि P3Y निमन्त्रणपत्रेण P3Y गुड्लक् कार्डेन आगामि रामनवमी महोत्सवस्य भूरि प्रचार कर्तुं शक्नोमि। परमजी, P3Y कृत्वा अहम् आत्मविश्वासी भवामि, स्थिरबुद्धिः भवामि। बहवः P3Y प्रचारं कृत्वा मम वाचनक्षमता एधै। अधिकतमं पुरा वा नवीन जनान् भूरि P3Y प्रचार कर्तुं शक्नोमि। जनान् P3Y वेल्फेयर फाउण्डेशन यूट्यूब चैनल तथा P3Y NCR इंडिया फेसबुक माध्यमे प्रातः 11 तथा सायं 7 च भूयमाना इलेक्ट्रॉनिक माध्यमेन कक्षायाः सूचनाम् अपि दास्यामि वा चैनलम् अनुसरणं कर्तुं हेतु प्रोत्साहितं करिष्यामि। परमजी, मया प्रशिक्षितानां जनानाम् अपि सर्वाः कार्याः सफलाः भवन्तु। येन परमजीः पराशक्ति यशं सम्मानम् एधेतां मम अपि मानम् एधै। परमजी, मम विद्यार्थीजीवनं तथा मम सन्तानानां विद्यार्थीजीवनवृत्ति भूरि सफला भवन्तु, सुखकारी भवन्तु। एतस्मिन् सत्रस्य वार्षिकपरीक्षासु अधिकतमम् आत्मविश्वासी भवामि। अध्यापकानां मित्राणां च अधिकतमं सहयोगं लभै। अध्ययने अतीव परिश्रमं करवाणि, प्रतिदिनं विद्यार्थिनिवेदनं पठानि च। एतस्मिन् वार्षिकपरीक्षासु मम मनोबलम् एधै, चित्तस्य एकाग्रता एधै, बुद्धिशक्ति स्मरणशक्ति च एधावहि। एतत् सत्रम् अतीव सफलं सुखकारिं च भवतु। परमजी, P3Y मासिक पत्रिका कैलेंडरानुसार एतस्मिन् मासे भूयमाना सर्वाः P3Y कुशल विद्यार्थी कक्षासु अनुसन्धान कक्षासु उपस्थितं भूत्वा स्वशक्तिं पुनर्सञ्चालितं करिष्यामि। वार्षिकपरीक्षासु सुखदपरिणामं लब्ध्वा परिजयः प्रति धन्यवादरूपे P3Y अनुभवान् परमधामम् आगत्य वा श्रवण दृश्य अथवा श्रवण P3Y मासिक पत्रिका कैलेंडरानुसार एतस्मिन् मासे भूयमाना सर्वाः P3Y कुशल विद्यार्थी कक्षासु अनुसन्धान कक्षासु उपस्थितं भूत्वा स्वशक्तिं पुनर्सञ्चालितं करिष्यामि। वार्षिकपरीक्षासु सुखदपरिणामं लब्ध्वा परमजीः प्रति धन्यवादरूपे P3Y अनुभवान् परमधामम् आगत्य वा दृश्य अथवा श्रवण इलेक्ट्रॉनिक माध्यमेन समूहे प्रसारितं कृत्वा प्रचारशक्तिं लब्धिष्यामि।
परं जी अप्रैल मासे भवमानाः सर्वाः उत्सवाः P3Y कृत्वा भूरि सुखकारी भवन्तु इत्यर्थे सर्वासु उत्सवकक्षासु अवश्यम् उपस्थिष्यामि। अप्रैल मासस्य सर्वाणि P3Y उत्सवानि बहवः सुखकारी भवन्तु। एतत् हेतु P3Y चतुर्थी कक्षा, P3Y एकादशी कक्षा, P3Y पूर्णमासी कक्षा स्व इच्छा पूर्ति हेतु अवश्यम् उपस्थिष्यामि। परं जी भवतः कृपया मार्च मासम् अतीव सुखारी अभवम् इत्यर्थे धन्यवाद परम जी, धन्यवाद परम जी, धन्यवाद परम जी। वर्ष 2024 मार्च मासस्य सर्वान् सुन्दरान् अनुभवान् धरोहर पुस्तके अपि लेखिष्यामि। दृश्य अथवा श्रवण इलेक्ट्रानिक् माध्यमेन समूहे प्रसारितं कृत्वा प्रचारशक्तिं लब्धिष्यामि। परं जी नियमित P3Y कृत्वा एतत् अप्रैल मासम् अपि पूर्वमासेनापि अधिकतमं सुखकारी भवतु इदं मम इच्छां पूरयत्। दशमे वाक्ये वदिष्यन्ति इच्छा पूर्णमाना भवितुम् एव पकरे भेंट राशि यस्मिन् अपि मुद्रा भवान् अर्जनं करोति स्वयं निर्धारितं कुरु। परमज्यै दास्यामि, जलम् अर्पणं करिष्यामि, पुष्पम् अर्पणं करिष्यामि। एकादश वाक्ये वदिष्यन्ति इच्छा पूर्णमाना भवितुम् एव एतस्मिन् मासे एकादश नवीनानां जनानां केनापि माध्यमेन P3Y प्रशिक्षयामि। परमज्यै निवेदनं करिष्यामि यत् एतस्मिन् अप्रैल मासस्य भवतः तथा मयि सर्वान् सुखदिच्छान् शीघ्रं पूर्णं भवन्तु। चरणं शरणं गच्छामि।